गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुःसाक्षात्परब्रह्म तस्मै श्रीगुरवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः तस्मै श्री गुरवे नमः पञ्चाशीत्युत्तर अष्टादशशततमवर्षस्य अक्टोबर् मासस्य एकत्रिंशः दिनाङ्कः शनिवासरः श्यामकुक्कुरस्थगृहे हरिवल्लभेन साकं परमहंसः प्रातः बलरामबसोः भ्रातृयः हरिवल्लभः परमहंसस्य प्रकोष्ठम् आगत्य तस्मै प्रणामं कृतवान् प्रधानन्यायवादी सः कटकनगरनिवासी परमहंसः तेन साकं किञ्चित् सम्भाषणं कृत्वा मास्तरम् अवदत् तस्य हृदये भक्तिः अस्ति तद्दिने अहं मम भावावस्थायाम् अपरम् एकम् अपश्यम् इति उक्तवान् किल सः अपरः एषः एव पश्य अतः एव सः आगतवान् सः कियान् सरलः इति परमहंसदेहस्वास्थ्यस्थितिम् आवेदयितुं डाक्टर्सर्कारगृहं प्रति मास्टरस्य गमनम् हरिवल्लभस्य गमनानन्तरम् परमहंसस्य देहस्वास्थ्यस्थितिम् आवेदयितुं मास्टरः डाक्टर् सर्कारस्य गृहं गतवान् डाक्टर् सर्कारः श्रीरामकृष्णस्य महिमचरणस्य अन्येषां भक्तानां च विषये उक्तवान् अनन्तरम् अवतारादिविषये किञ्चित् सम्भाषणं कृतवान् मिश्रेण साकं परमहंसस्य सम्भाषणम् प्रातः एकादशवादनसमये परमहंसः भक्तैः साकं स्वस्य प्रकोष्ठे उपविष्टवानस्ति अस्ति मिश्रनामकक्रैस्तभक्तेन साकं संलपन्नस्ति सः पश्चिमभारते विद्यमानस्य क्वेकर् सम्प्रदायस्य कस्मिंश्चित् कुटुम्बे प्राप्तजन्मा तस्य वयः माकिम् पञ्चत्रिंशद्वर्षाणि सः बहिः पाश्चात्यवेषं धरति स्म अन्तः काषायवस्त्रं धरति स्म तस्य सोदरः एकः स्वस्य विवाहदिने एव मृतवान् तेन साकम् अपरः सोदरः अपि मृतवान् तद्दिने एव मिश्रः संसारत्यागं कृतवान् मिश्रः सर्वभूतेषु विद्यमानः रामः एकः एव श्रीरामकृष्णः रामः तु एकः एव किन्तु तस्य नामानि सहस्रशः सन्ति यं क्रैस्तजनाः गाड् इति व्यपदिशन्ति तमेव हिन्दुजनाः रामः कृष्णः ईश्वरः इत्यादिनामभिः व्यपदिशन्ति हिन्दुजनाः यत् जलम् इति वदन्ति तदेव क्रैस्तजनाः ವ್ಯಪಿಶಿ ಮುಸ್ಲಿಂ ಜನಾ ಇಶ್ ಕ್ರೈಸ್ತಜನಾ ಗಾಡ್ ಇಶೆ ತಮೇವ ಮುಸ್ಲಿಂ ಜನಾ ಅಲ್ಲಪದ ಮಿಶ್ರ येसुः केवलं मेरीपुत्रः न सः भगवानेव भक्तान् परमहंसम् अङ्गुल्या निर्दिश्य एषः इदानीं युष्माभिः एवं दृश्यमानः अस्ति किल एषः साक्षात् भगवान् एव एतदवगन्तुं युष्माभिः इतोपि नेत्रं न प्राप्तमस्ति अहं पूर्वं ध्याने एतस्य दर्शनं कृतवानस्मि इदानीम् एतम् अत्र साक्षात् पश्यन्नस्मि तदा एषः एकस्मिन् उद्याने एकस्मिन् उन्नते आसने उपविष्टवान् आसीत् भारते चत्वारः महान्तः सन्ति मुम्बापुर्यां तुकारामः काश्मीरे राबर्ट् मैकेल् अत्र एषः श्रीरामकृष्णः पूर्ववङ्गप्रदेशे अपरः एकः च श्रीरामकृष्णः तर्हि त्वं दर्शनानि प्राप्नोषि वा मिश्रः आम् अहं यदा गृहे वसामि स्म तदा एव ज्योतिदर्शनं भवति स्म तत्पश्चात् एसोः दर्शनं, दर्शनं लब्धम् तद्रूपं वर्णयितुं न शक्यते किञ्चित् समयानन्तरं मिश्रः स्वेन धृतं कोट् युतकम् इत्यादिकं सर्वम् अपनीय स्वेन धृतं काषायवस्त्रं भक्तेभ्यः दर्शितवान् परमहंसः वरण्डं गत्वा प्रतिनिवृत्य एषः मिश्रः वीरासने स्थितवान् इव मया दर्शनं लब्धम् इति अवदत् एवं वदन् परमहंसः समाधिस्थः एव अभवत् इदानीं परमहंसः किञ्चित् प्रकृतिस्थः भूत्वा मिश्रं पश्यन् पश्यन् हसन्नस्ति इतोपि भावाविष्टः सन्नेव तस्य हस्तं गृहीत्वा तव हृदयं यदर्थं व्याकुलितमस्ति तत् त्वया लभ्यते इति अवदत् मिश्रः बद्धाञ्जलिः सन् तद्दिने एव मम सर्वस्वं भवते समर्पितवानस्मि इतोपि भावाविष्टः परमहंसः हसन्नेव अस्ति श्रीरामकृष्णः गत्वा स्वस्थाने उपविष्टवान् मिश्रः स्वस्य पूर्वाश्रमे घटिताः स्वभ्रात्रोः मरणादिघटनाः भक्तान् उक्तवान् परमहंसः मिश्रं सम्यक् सन्द्रष्टुं भक्तान् अवदत्